अस्य श्रीमहाकालशनि पिप्पलाद ऋषिः अनुष्टुप् चन्दः चम्बीजम् आयसी शिक्तिः कालपुरुषायते कीलकं शनिग्रहप्रीत्यर्थे पाठे विनियोगः अङ्गन्यासः ॐ महोग्राय नमः मूर्ध्नि ॐ वैवस्वताय नमः मुखे ॐ मन्दगमनाय नमः गणे ॐ महाग्रहाय नमः बाहुभ्याम् ॐ महाकालाय नमः हृदये ॐ कृशतनवे नमः गुह्ये ॐ बुडुचराय नमः जानवी ॐ शिनेश्चराय नमः पादुंदाभ्यां नमः ं सिनिश्चराय नमः सिनिश्चराय नमः सिनिश्चराय नमः नीलाद्रिशोभाञितदिव्यमूर्तिः खड्गी त्रिदण्डीशरचापहस्तः शिम्भुं महाकालस्य निपुरारिः जयत्वशेषासुरनाशकारि नमःकालशरीराय कालनुन्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः कालरूपं च भैरवं मृत्युञ्जयौ महाकालं नमस्यामि सिनेश्चरम् दातारं सर्वभव्यानां भक्तानामभयङ्करं मृत्युञ्जेयं महाकालं नमस्यामि शेश्चरं भर्तारं ग्रहदोषाणां फलानामधिकारिणं मृत्युञ्जेयं महाकालं नमस्यामि शेश्चरम् कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालम् नमस्यामि शेश्चरम् सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युंजयं महाकालम् नमस्यामि शेश्चरम् कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनिश्चरम् अकालमृत्युहरणम् अपमृत्युनिवारणं मुरुच्चु मृत्युञ्जयं महाकालं नमस्यामि शनिश्चरम् कालरूपेण संसारं भक्षयन्तं महाग्रहम् मृत्युञ्जयं महाकालम् नमस्यामि सिनेश्चरम् दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालम् नमस्यामि सिनेश्चरम् ग्रहाणां ग्रहभूतानां सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शेश्चरं <laughs> कालस्य वशगाः सर्वेण कालः कस्यचिध्वचः तस्मात् त्वां कालपुरुष प्रणतोऽस्मि कालदेव जगत्सर्वं, काल एव विलीयते कालरूपस्वयं शिम्भुः कालात्मा ग्रहदेवता चण्डीशो रुद्रढाकिन्यां क्रान्तश्चण्डीश उच्यते कलितो नद्यां समारूढोरसाधिपः చండీశ సుఖ పునః జిహ్వయాలిత క్షితజస్తీశో స్థిరాత్మా విద్యుదాయ నమన్ మనుషా శనితుష్కర శివే ఆద్యంతే శను మేనం జపే నర यपटे सृणया द्वापि ज्ञात्वा सम्पूज्य भक्तितः तस्य मृत्युभयं नैव शतवर्षावधिप्रिये शिं नमः अस्य श्रीमहाकालशनि स्तोत्रमन्त्रस्य पिप्पलादऋषिः अनुष्टुप् चन्दः चम्बीजम् आयसी शिक्तिः कालपुरुषायते कीलकं शनिग्रहप्रीत्यर्धे पाठे विनियोगः अङ्गन्यासः ॐ महोग्राय नमः मूर्ध्नि ॐ वैवस्वताय नमः मुखे ॐ मन्दगमनाय नमः गणे ॐ महाग्रहाय नमः बाहुभ्याम् ॐ महाकालाय नमः हृदये ॐ कृशतनवे नमः गुह्ये ॐ बुडुचराय नमः जानवी ॐ शिनेश्चराय नमः पादुदाभ्यां नमः ं सिनिश्चराय नमः सिनिश्चराय नमः सिनिश्चराय नमः नीलाद्रिशोभाञ्चितदिव्यमूर्तिः खड्गी त्रिदण्डीशरचापहस्तः शम्भुम्महाकालस्य निपुरारिः जयत्वशेषासुरनाशकारि नमःकालशरीराय कालनुन्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः कालरूपं च भैरवं मृत्युञ्जयौ महाकालं नमस्यामि सिनेश्चरं दातारं सर्वभव्यानाम् भक्तानामभयङ्करं मृत्युंजेयं महाकालं नमस्यामि शिनेश्चरं कत्तारं फलानामधिकारिणम् फलानामधिकारिणं मृत्युञ्जेयं महाकालं नमस्यामि शिनेश्चरं <laughs> कत्तारं सर्वदुःखानां दुष्टानां भयवर्धनम् मृत्युञ्जयं महाकालं नमस्यामि शेश्चरं सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनिश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणम् मृत्युञ्जयं महाकालं नमस्यामि शेश्चरम् अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनिश्चरं कालरूपेण संसारं भक्षयन्तं महाग्रहम् मृत्युञ्जयं महाकालम् नमस्यामि सिनेश्चरं दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनम् मृत्युञ्जयं महाकालम् नमस्यामि सिनेश्चरम् ग्रहाणां ग्रहभूतानां सर्वग्रहनिवारणम् मृत्युञ्जयं महाकालं नमस्यामि शिनेश्चरं कालस्य वशगाः सर्वेण कालः कस्यचिध्वचः तस्मात् त्वां कालपुरुष प्रणतोऽस्मि सिनेश्चर कालदेवजगत् काल एव विलीयते కాళ రూస్వయం శంభు కలాత్మా్రహదీశోరుద్రడాకిన్యా క్రాంతశీశ ఉచ్యతేలి నద్యా సమాఢోరసీప చండీశ సుఖ సంయుక్ జిహ్వయాలి పునః क्षितजस्तामसीशोभि स्थिरात्मा विद्युदायुधः न मन्तु मनुरित्येषा शनितुष्किरः शिवे आद्यन्ते अष्टोत्तरशतम् मनुमेनं जपे नरः यः पटेत् शृणया द्वापि सम्पूज्य भक्तितः तस्य मृत्युभयं नैव शतवर्षावधिप्रिये शिं शनिश्चराय नमः महा। इति महाकालशनिस्तोत्रं सम्पूर्णम्